ओम सहस्राक्षं शतधारमूषिभिः पावनं कृतं तेन सहस्रधारेण पौमानः पुनातुमाम येन पूतमन्तरिक्षं यस्मिन् वा पुरशीषितः तेन सहस्रधारेण पौमानः पुनातुमाम येन पूते द्यावा पृथिवी आपः पूता आथो स्वः तेन सहस्रधारेण पौमानः पुनातु माम एन पूते अहोरात्रे दिशः पूत ऊत एन प्रदिशः तेन सहस्रधारेण पौमानः पुनातु माम एन पूतो सूर्यचंद्रमसो नक्षत्राणि भूतकृतः स एन पूतः तेन सहस्रधारेण पौमानः पुनातु माम एन पूता वेदिरग्नियः पर्दियः सह एन पूता तेन सहस्रधारेण पौमानः पुनातु माम एन पूतं बहिर्रज्यमथं हविरेन पूतो यज्ञो वषट्कारो हूता हतिः तेन सहस्रधारेण पौमानः पुनातु माम एन पूतो विहिर्यो याभ्यां यज्ञो अधिर्निर्मितः तेन सहस्रधारेण पौमानः पुनातु माम एन पूता अश्वा गावो अथो पूता अजावयः तेन सहस्रधारेण पौमानः पुनातु माम एन पूता रुचः सामानी यजुर्ब्राह्मणं सह एन पूतं तेन सहस्रधारेण पौमानः पुनातु माम एन पूता अथर्वाग गिरसो देवताः सह एन पूतः तेन सहस्रधारेण पौमानः पुनातु माम एन पूता ऋतवो एनार्तवा एभ्यः संवत्सरो अधिनिर्मितः तेन सहस्रधारेण पौमानः पुनातु माम एन पूता वनस्पतयो वनस्पत्या औषधयो ओरुदः सह एन पूता तेन सहस्रधारेण पौमानः पुनातु माम एन पूता गंधर्वाप्सरसः सर्पपुण्यजनः सह एन पूतः तेन सहस्रधारेण पौमानः पुनातु माम एन पूता पर्वतः हिमवन्तो वैश्वानरः परिभुवः सह एन पूतः तेन सहस्रधारेण पौमानः पुनातु माम एन पूता नद्यः सिन्धवः समुद्रः सह एन पूतः तेन सहस्रधारेण पौमानः पुनातु माम एन पूता विश्वदेवाः परमेष्टि प्रजापतिः तेन सहस्रधारेण पौमानः पुनातु माम एन पूतः प्रजापतिर्लोकं विश्वभूतं स्वराज्यभार तेन सहस्रधारेण पौमानः पुनातु माम एन पूतः स्तनयन्तुरपामुस्सः प्रजापतिः तेन सहस्रधारेण पौमानः पुनातु माम एन पूतमृतं सत्यं तपो दीक्षां पूतयते तेन सहस्रधारेण पौमानः पुनातु माम एन पूतमिदं सर्वयद्भूतं यच्च भव्यं तेन सहस्रधारेण पौमानः पुनातु माम श्री स्वामी चरणार्पणमस्तु।